अस्तु, तर्हि प्रश्नाः सन्ति वा केऽपि? महोदय, प्रश्नः अस्ति। वदतु। गतपाठे वयं सोपानः जातः। It's all in circular logic. We start with sir and end with sir. So what did we accomplish? You start with. I had the same. I mean, we are going round and round. So why stop at the third? You again go back to first. रौण्ड् अण्ड् रौण्ड् तु नास्ति, कथं वा वक्तुं शक्नुमः रौण्ड् अण्ड् रौण्ड् इति? एकवारमेव रौण्ड् इति अङ्गीकरोमि। यथा उदाहरणमत्र पश्यन्तु, रामस्तिष्ठति, अत्र ससजुषोः रुः इत्यनेन रामर्तिष्ठति। दृश्यते वा मम स्क्रीन्? Yes. तदनन्तरं खरवसानयोर्विसर्जनीयः इत्यनेन रकारस्य स्थाने विसर्गः, विसर्जनीयस्य सः इत्यत्र रामस्तिष्ठति इति आगच्छति। तस्मात् अनन्तरं पुनरेकवारं ससजुषोः रुः न भवति। कथं? Mother, it looks the same. Step number 3 versus step number 1. Both are Ramas Tishtiti. So why not apply again? आमामां, बहु उत्तमः प्रश्नः। तर्हि अत्र पूर्वत्रासिद्धम् इति आगच्छति। अत्र यत् कार्यं भवति एतत् कार्यं खर्वसानयोर्विसर्जनेन द्रष्टुं न शक्नोति। सूत्रसङ्ख्या यदि दृश्यामः चेत् एतस्य का संख्या, कोऽपि स्मरति चेत् वदतु। 8 to 66. एतस्य किम्? 8 to 66. ससजुषोः रुः इत्यस्य? महोदय, 8 to 66. अस्तु, लिखामि अत्र एकनिमिषम्। 8 to लिखामि 66 इति। अत्र खर्वसानयोर्विसर्जनीयः 8 3 15. 8 3 15 खलु? अत्र 8 3 34. 8 3 34। अत्र संख्या वर्धते। अत्र संख्या एतस्य कार्यं खर्वसानयोर्विसर्जनीयः द्रष्टुं न शक्नोति। विसर्जनीयस्य सः इत्यस्य कार्यम् एकवारं जातं चेत् तत् कार्यम् एतस्य दृष्ट्या नास्ति एव। तर्हि सर्क्युलर् नास्ति। प्रश्नः कः उदेति अत्र? आरम्भे एव वयं रामस्तिष्ठति इत्यत्र आरम्भं कृतवन्तः, तर्हि पुनरेकवारम् अत्र एव रामस्तिष्ठति कथं वा न भवेत् इति प्रश्नः उदेति। रामस्तिष्ठति इति प्रथमे सोपाने यानि पदानि सन्ति तयोः साक्षात् वर्णमेलनं किमर्थं वा न भवति इति प्रश्नः उदेति। किन्तु तत्र तु एतस्य सूत्रस्य प्रसक्तिः अस्ति, तस्मात् कारणात् एतत् कार्यं कर्तव्यमेव। सन्धिः अस्ति चेत् सन्धेः विवक्षा अस्ति। सन्धिः कुर्मः वा न कुर्मः इत्यस्य विषये वक्तुः विवक्षा अस्ति। किन्तु एकवारं सन्धिकार्यं भवेत् इति मार्गं गृह्णामः चेत् तत्र यानि सोपानानि भवितुम् अर्हन्ति तानि सर्वाणि कर्तव्यानि एव। तत्र न कोऽपि विकल्पः अस्ति। स्पष्टः वा विषयः? अत्र रामः तिष्ठति इति यदि कोऽपि वदति मया तत्र सन्धिः न करणीया, वाक्ये अहं रामः तिष्ठति इत्येव वदामि, तत्र मम विवक्षा नास्ति इति कोऽपि वदति इति चिन्तयतु। सन्धेः
विवक्षा नास्ति तत्र न कोऽपि क्लेशः। किन्तु यदि सन्धिः करणीयः इति निर्णयः जातः चेत् तत्र सन्धि अवसरे येषां सूत्राणां प्रसक्तिः भवति तेषां सर्वेषां तत्र कार्यं तु भवेदेव। तत्र यथा अस्माकं विवक्षा तत्र तथा न कर्तुं शक्नुमः। तत्तु स्पष्टं खलु? स्पष्टं वा न स्पष्टं? रामः तिष्ठति इति आरम्भे अस्ति इति चिन्तयतु। यदि कोऽपि एतद् वाक्यं वदति, वाक्य वदन अवसरे वक्तुः न कापि विवक्षा अत्र सन्धिः करणीया इति, तथा चेत् तत्र तु किमपि कार्यं न भवति, न कोऽपि भ्रमः न कोऽपि क्लेशः। स्पष्टं? यदि सन्धिः करणीयः इति निर्णयः जातः वक्तुः विवक्षानुगुणं, तदा किं भवति? अत्र कथं वा सन्धिः करणीयः इति प्रश्नः उदेति। तत्र विसर्गसन्धि दशायां काचन भिन्ना प्रक्रिया अस्ति। तत्र एतस्य पदस्य मूलरूपं दृष्ट्वा एव कार्यं भवति। तस्मात् कारणात् प्रथमं सोपानं रामस्तिष्ठति इति आगच्छति। इति आगच्छति चेत् अष्टाध्याय्यां यानि सूत्राणि सन्ति तानि सर्वाणि सूत्राणि अत्र आगत्य पश्यन्ति कस्य कार्यं वा अत्र भवेत् इति। तस्मिन् अवसरे ससजुषोः रुः सूत्रं वदति मम कार्यम् अत्र भवति, मम प्रसक्तिः अस्ति, तत्र तस्य कार्यं भवेदेव। तत्र अन्यानि सोपानानि आगत्य कार्यं कुर्वन्ति। सोपानानुगुणं यदा वयम् अग्रे सरेम तत्र कस्यचित् सोपानस्य एतत् फलमस्ति, रामस्तिष्ठति। अस्मिन् अवसरे यद्यपि सर्वाणि अष्टाध्याय्यां विद्यमानानि सूत्राणि पश्यन्ति, कस्यापि अत्र प्रसक्तिः नास्ति। एतत् सूत्रं कार्यं न कर्तुं शक्नुवन्ति। किमर्थं? पूर्वत्र असिद्धमित्यनेन। आम्, अस्मिन् अवसरे केवलं वर्णमेलनम् एव भवितुम् अर्हति। तस्मात् कारणात् अग्रिमा प्रक्रिया। स्पष्टं? स्पष्टं। एक अन्यत् प्रश्नः अस्ति। ससजुषोः रुः यथा अस्ति, यानि वर्णानि सन्ति, ये वर्णाः सन्ति तेषामेव उच्चारणं। ससजुषोः रुः। जुषोः। जुषोः। अत्र एक क्लैरिफिकेशन। सकार पदान्ते अस्ति वा? तत्र सूत्रस्य विषये यथा वयं दृष्टवन्तः, ससजुषोः रुः पदस्य, तर्हि पदान्तस्य एव, येन विधिस्तदन्तस्य अलोन्तस्य परिभाषा सूत्रमागतं। पदस्य इत्यस्य अधिकारः अस्ति, तस्मात् कारणात् अन्तिमस्य सकारस्य एव। भवतः प्रश्नः अस्ति, सकारस्य स्थाने रेफः इति सूत्रं वदति, किन्तु यः सकारः कुत्र वा भवेत्, पदस्य अन्ते एव भवेत् वा पदस्य मध्ये अपि इति प्रश्नः प्रायः। तर्हि सूत्रस्य अनुवृत्तिसहितसूत्रं द्रक्ष्यामः चेत् तत्र स्पष्टता भवति, पदस्य अन्ते एव विद्यमानस्य सकारस्य स्थाने रेफः। तत्र पदस्य अन्ते न दर्शितम्। साक्षात् सूत्रे नास्ति, तत्र एव भ्रमः भवति। सूत्रे साक्षात् कानि पदानि सन्ति? ससजुषोः रुः पदस्य अधिकारः, तस्मात् कारणात् पदत्रयम् अस्ति अत्र। पदत्रययुक्तं सूत्रमिति। अत्र पदस्य इत्येव उक्तमस्ति। तेन किं भवति? सजुषः इत्यस्य यदि चिन्ता न करणीया तर्हि सः रुः पदस्य इत्यस्य एव चिन्तां करोतु। तस्मिन् प्रसङ्गे किं? सकारस्य पदस्य सकारस्य स्थाने रुः इत्यस्य अर्थः कः भवति? एतदेव यदि अहं द्रक्ष्यामि, अत्र लिखामि।
द्विवारम् आगतः। एतत् सूत्रं तु एतदस्ति इति स्पष्टं। ससजुषोः रुः पदस्य इति अधिकारः, तस्मात् कारणात् ससजुषोः रुः पदस्य इति अनुवृत्तिसहितसूत्रं तदपि स्पष्टं। अत्र सः सजुषः अनयोः रुः इति उक्तम् अस्ति। अस्माकं तत्र लक्ष्यं किम् अस्ति सः विषये, तर्हि सजुषः इत्यस्य चिन्ता मास्तु, तदपि स्पष्टं। तर्हि सः रुः पदस्य, सः इति षष्टिः, रुः इति प्रथमा, तर्हि सकारस्य स्थाने रुः पदस्य इति सूत्रं वदति। सत्यं। तर्हि अत्र किं भवति, पदस्य इत्यस्य षष्ठीविभक्तिः, सः इत्यस्य षष्ठीविभक्तिः, विशेषणविशिष्यभावः इति वयं जानीमः। सुन्दरं बालकं पश्यतु इति कोऽपि वदति चेत् सुन्दरं बालकं द्वयोः पदयोः द्वितीयाविभक्त्यन्तं रूपे, तस्मात् कारणात् तयोः अन्वयः भवति। तर्हि एतस्य अर्थः किं भवति, पदस्य सकारस्य, सः इत्यस्य स्थाने अहं सकारस्य इति लिखामि, तेन स्पष्टता भवेत्। रेफः आदेशः सकारस्य स्थाने इति इत्यस्य अर्थः खलु एतावत्पर्यन्तं। सः पदस्य रुः इत्युक्ते किं, पदस्य सकारस्य स्थाने रेफः आदेशः इत्यपि स्पष्टं। तर्हि पदस्य सकारस्य इति दत्तमस्ति, तर्हि विशेषणविशिष्यभावः अस्मान् किं सूचयति, सकारः पदं प्रथमाविभक्त्यन्तं रूपम् यदि लिखामि चेत् कथं वा लिखामि, सकारः पदम् इत्येव लिखामि। यथा अहम् उक्तवान्, सुन्दरं बालकं पश्यतु इति वाक्यमस्ति। अत्र सुन्दरं बालकम् इत्यनयोः पदयोः परस्परम् अन्वयं भवति, सम्बन्धं भवति इति वयं जानीमः। श्लोके अपि यानि पदानि समानविभक्तौ सन्ति तानि एकवारम् एव दृष्ट्वा तस्य अर्थः भवति अस्माकम् इति वयं जानीमः, तत्र न कोऽपि भ्रमः। तर्हि सुन्दरं बालकम् अस्ति चेत् इत्यनयोः सम्बन्धः अस्ति इत्यस्मात् कारणात् तस्य अर्थः किं भवति, प्रथमाविभक्त्यां यदि अहं लिखामि चेत् कथं वा लिखामि, सुन्दरः, वदतु, सुन्दरः बालकः, सुन्दरः बालकः इति प्रथमाविभक्तिरूपं, कर्मपदं भवति, तस्मात् कारणात् द्वयोः पदयोः द्वितीयाविभक्तिरूपं सुन्दरं बालकं। तत् स्पष्टमस्ति। तर्हि अत्र किं भवति, पदस्य सकारस्य स्थाने रेफः आदेशः इत्य पदस्य इत्यस्य षष्टिः, सकारस्य इत्यस्य षष्टिः, षष्टिविभक्तिः। तर्हि अस्मान् किं सूचयति, कश्चन सकारः इति पदमस्ति। सुन्दरः बालकः यथा अस्ति तथैव अत्रापि कश्चन किञ्चित् पदमस्ति, तत् पदं किमस्ति, सकारः इति किञ्चित् पदम् इत्येव इत्यस्य अर्थः खलु। तर्हि एतेन किं सूचितं, सकारः इति पदमस्ति, तस्य पदस्य स्थाने रेफः आदेशः इति सूत्रस्य अर्थः भवति। कस्य स्थाने रेफः आदेशः, सकारः इत्येव पदं भवेत्। यथा वाक्ये बहूनि पदानि सन्ति, उदाहरणार्थं रामः इति गच्छति, चलति, तत्र किञ्चित् पदं भवेत्। कः पदं, किं पदं, सकार एव इति पदम् अस्ति चेत् तस्य स्थाने रेफः आदेशः, विसर्गसन्धिः अवसरः अस्ति इति चिन्तयतु, तत्र सकारस्य स्थाने रेफः आदेशः, एतादृशम् एतस्य अर्थः भवति इत्यस्य सूत्रस्य ईदृशः अर्थः भवति। सत्यं। तत्र अस्माकं कृते भ्रमः भवति। एतेन सूत्रेण केवलं सकारः पदस्य स्थाने रेफः आदेशः विहितः वा अन्यः कोऽपि अर्थः। यत्र कुत्रचित् भ्रमः अस्ति तत्र किं भवति, परिभाषासूत्राणि आगत्य तस्य भ्रमस्य निराकरणं करोति, सन्देहस्य निराकरणं कुर्वन्ति परिभाषासूत्राणि। तदेव तेषां प्रयोजनं, परिभाषासूत्राणां प्रयोजनं तदेव। यत्र कुत्रापि भ्रमः भवितुम् अर्हन्ति, विशेषतया विधिसूत्राणां प्रसक्तिविषये
तस्मिन् अवसरे भ्रमनिवारणाय परिभाषासूत्राणि कार्यं कुर्वन्ति इति वयं जानीमः। अत्र एतादृशं परिभाषासूत्रमस्ति येन विधिः तदन्तस्य। तत् किं वदति? एकवारम् अष्टाध्यायी.com इति सर्वे पश्यन्ति खलु, तत्र एकवारं पश्यन्तु। सूत्रपाठः मया पूर्वम् उक्तमस्ति, किन्तु एकवारं पुनरेकवारम् अत्रैव दर्शयामि। येन विधि येन विधिस्तदन्तस्य। किमस्ति अत्र? विशेषणेन निर्दिष्टः विधिः तं विशेषणं स्वीकृत्य अपि भवति, तदन्तं स्वीकृत्य अपि च भवति इति सूत्रार्थः। तर्हि अत्र पश्यन्तु, विशेषणेन निर्दिष्टः विधिः। विशेषणेन इत्युक्ते अष्टाध्यायी मध्ये एव सूत्रार्थः अस्ति वा? अन्यस्मिन् पुस्तके अस्ति वा? अष्टाध्याय्यां तु केवलं सूत्राणि एव खलु। कुतः सूत्रार्थः आगच्छति? अत्र अष्टाध्यायी.com इत्यत्र वा? ऐ मीन् कस्मिन् पुस्तकात् सूत्रार्थः? महाभाष्यात् वा? महाभाष्यमस्ति, सिद्धान्तकौमुदीमस्ति, बहवः ग्रन्थाः सन्ति तस्य विषये तु। तस्य अत्रापि यदि भवन्तः पश्यन्ति चेत् अत्र सिद्धान्तकौमुदी, बालमनोरमा, तत्त्वबोधिनी एतादृशग्रन्थाः सन्ति। तत्र सूत्रस्य विषये व्याख्यानं सन्ति, वृत्तयः सन्ति। तत्सर्वम् अत्र द्रष्टुं शक्नुमः, तदपि अस्ति अत्र। किन्तु अत्र सूत्रस्य प्रायः कः अर्थः इत्यपि दत्तमस्ति अस्मिन् जालपुटे, सूत्रार्थः इत्यत्र। तत् वाक्यमेव कुतः आगच्छति इति अहं ज्ञातुमिच्छामि। एतद्वाक्यं वा? एतद्वाक्यम् अर्थं यत् अस्ति सूत्रस्य, साक्षात् कुतः आगतः इति प्रायः न भवेत्। प्रायः सूत्रस्य अर्थः एतस्य जालपुटस्य लेखकेन स्वयमेव लिखितमस्ति इति मन्ये। कुत्रचित् आङ्ग्लभाषायामपि सः लिखितवान्। अत्र अस्ति खलु, अ विधि मेन्शन्ड यूजिंग एन एडजेक्टिव हैपेंस, एतादृशम्। एतद्वाक्यं कुतः आगतः? न तु महर्षि पतञ्जलि तावदेव। Who is the author of this website? नीलेश बोडस् इति एकः महोदयः अस्ति। बहु महान् कार्यं कृतं तेन, महत् कार्यं कृतं तेन। अग्रे अपि सः Is lot of work? Oh yes, amazing work. I think it's a revolutionary work he is doing for all of us. अस्तु, तर्हि अत्र सूत्रस्य अर्थः किम् अस्ति? विशेषणेन निर्दिष्टः विधिः। विशेषणेन निर्दिष्टः इत्युक्ते किम्? अस्माकम् अत्र अहं लिखितवान् डाक् मध्ये, पदस्य सकारस्य, अत्र सकारस्य इति पदस्य विशेषणं भवति। विशेषणविशेष्यभावः अत्र अस्ति इति अस्माभिः दृष्टं। सुन्दरं बालकं पश्यतु इति तावदेव अत्र विशेषणं किं? विशेष्यः कः? अत्र विशेषणमिति सकारस्य, विशेष्य इति पदस्य, सकारस्य पदस्य स्थाने रेफः आदेशः। कस्य पदस्य? सकारस्य पदस्य। कीदृशः बालकः? सुन्दरः बालकः। स्पष्टं? तस्मात् कारणात् सुन्दरः इति विशेषणं, बालकः इति विशेष्यः। तत्तु स्पष्टं? तथैव अत्रापि पदस्य इति विशेष्य, यस्य विशेषणं सः विशेष्यः। स्पष्टं? विशेषणं किं? सुन्दरः। कस्य विशेषणं? सुन्दरः बालक इत्यस्य। तर्हि बालक इति विशेष्यः। अत्र पदस्य विशेष्यः, सकारस्य विशेषणम्। अत्र किं भवति? सकारस्य स्थाने रेफः आदेशः। तर्हि विशेषणेन किमपि कश्चन विधिः अत्र उक्तः अस्ति, विहितः अस्ति। एतस्मिन् सूत्रे सकारस्य इति विशेषणेन कश्चन विधिः, कः विधिः? स्थाने रेफः इति विधिः। विधिः इत्युक्ते कार्यं,
विहितः अस्ति, कश्चन कार्यं किञ्चित् कार्यं विहितः अस्ति, विहितम् अस्ति। एतत् सूत्रं किं वदति? परिभाषासूत्रं विशेषणेन निर्दिष्टः विधिः तं विशेषणं स्वीकृत्यपि भवति, तदन्तं स्वीकृत्य अपि च भवति। तं विशेषणं स्वीकृत्य अपि भवति इत्युक्ते किम्? यदि कश्चन सकार इत्येव पदः अस्ति तर्हि तस्य स्थाने रेफ आदेशः, किन्तु तदेव इति नास्ति। यः सकारः अन्ते अस्ति चेत् तत्रापि एतस्य कार्यम् इति एतत् परिभाषासूत्रं वदति। उदाहरणार्थम् अत्रैव उदाहरणार्थं किमपि अस्ति वा? अस्तु, अत्र न गच्छामः, अस्माकम् उदाहरणमेव द्रक्ष्यामः। तत् स्पष्टम्? अत्र न तु केवलं सकारस्य पदस्य स्थाने रेफ आदेशः, किन्तु अन्त्यस्य अपि, पदस्य अन्ते तद्विशेषणं यस्य अन्ते अस्ति तस्य शब्दस्य। इति दृश्यते वा? येन विधिः स्वस्य रूपस्य तदन्तस्य इति सम्पूर्णसूत्रम्। तत्रापि अन्यानि अपि अनुवृत्तयः सन्ति, तत्र अन्ये अपि आहत्य येन विधिः स्वस्य रूपस्य तदन्तस्य इति सम्पूर्णसूत्रं। तस्य कः अर्थः? येन विशेषणेन विधिः निर्दिष्टः तं विशेषणं स्वीकृत्य अपि विधिः भवति, तथैव यस्य अन्ते विशेषणम् अस्ति तस्य शब्दस्य अपि इति एतस्य अर्थः। तर्हि अस्माकम् उदाहरणे किं भवति? सकारस्य स्थाने रेफः इति सूत्रे साक्षात् उक्तमस्ति इति स्पष्टम्? साक्षात् सूत्रे एतत् तु उक्तमस्ति इत्यस्य विषये कोऽपि भ्रमः? सकारस्य स्थाने रेफ इति स्पष्टं वा न स्पष्टं? स्पष्टं महोदय। तत्तु स्पष्टं। तर्हि अन्यः किं भवति अत्र? यस्य शब्दस्य अन्ते सकारः तस्य स्थाने अपि रेफः आदेशः इति अन्यः अर्थः। Right. साक्षात् सूत्रे किमस्ति? सकारस्य स्थाने रेफः, अनन्तरं पदस्य इत्यस्य अधिकारः अस्ति, तस्मात् कारणात् पदमपि आगच्छति अत्र। यदि सूत्रस्य साक्षात् अर्थः एव यदि वयं स्वीकुर्मः चेत् तर्हि अर्थः किं भवति? केवलं सकारः इति पदस्य स्थाने रेफः आदेशः इति साक्षात् अर्थः, वाच्यार्थः, साक्षात् अर्थः। साक्षात् अर्थः वाच्यार्थः इत्युक्ते किम्? यदि कोऽपि वदति बहिः गच्छतु, तस्य कः अर्थः? बहिः गच्छतु, कश्चन प्रकोष्ठः अस्ति तस्मात् बहिः गच्छतु। तर्हि यः वदति सः किम् उक्तवान्, तस्य कः अर्थः, किमर्थम् उक्तवान्, एतत् सर्वं वयं जानीमः वा? न जानीमः। लिटरल् मीनिङ्ग् इति आङ्ग्लभाषायां स्पष्टं। वाच्यार्थ इत्युक्ते लिटरल् मीनिङ्ग्, साक्षात् अर्थः। पदस्य सकारस्य स्थाने रेफः आदेशः इत्यस्य वाच्यार्थः, लिटरल् मीनिङ्ग् किमस्ति? सकारः इति पदम् अस्ति, तस्य पदस्य स्थाने रेफः आदेशः। अत्र कोऽपि क्लेशः? लिटरल् मीनिङ्ग् किमस्ति इत्यस्य अवगमनार्थे? नास्ति इति मन्ये। तर्हि एतत् वाच्यार्थः इत्येव यदि वयं स्वीकुर्मः चेत् तत्र क्लेशः भवति। तेन बहुषु स्थलेषु कार्यं किं भवति इत्यस्य विषये भ्रमः भवति। एतादृशमेव साक्षात् उक्तं नास्ति इत्येव अस्ति चेत् बहवः क्लेशाः भवन्ति। तस्मात् कारणात् परिभाषासूत्रं वदति, परिभाषासूत्रं किं वदति? येन विधिः तदन्तस्य
इति परिभाषासूत्रं किं वदति? येन विधिः, येन इत्युक्ते केन? विशेषणेन। अत्र विशेषणं किमस्ति? सकारः। कस्य? पदमित्यस्य। सकारेण विधिः उक्तमस्ति। कः विधिः उक्ता अत्र? उक्तः किं किं कार्यम् उक्तमस्ति? रेफः आदेशः तस्य स्थाने। तर्हि येन विधिः, तस्य स्थाने यत् कार्यम् उक्तमस्ति तत् कार्यं तु भवति एव। तस्मात् परं यद् विशेषणम् अस्ति तद् विशेषणं कस्यचित् शब्दस्य अन्ते अस्ति चेत् तस्य पदस्य स्थाने अपि रेफः आदेशः, तस्य शब्दस्य पदस्य इति चिन्तयतु। स्पष्टं? सकारस्य स्थाने रेफः आदेशः इति साक्षात् अर्थः, वाच्यार्थः। येन विधिः ददन्तस्य इति परिभाषासूत्रम् आगत्य किं वदति? न केवलं सकारस्य पदस्य स्थाने रेफः आदेशः, किन्तु सकारः यस्य कस्यचित् शब्दस्य अन्ते भवति तस्य शब्दस्य अपि रेफः आदेशः इति एतस्य परिभाषा। वदतु। शब्दस्य वा वर्णस्य वा? पदस्य। शब्दस्य अन्ते यः सकारः अस्ति तत् वर्णस्य एव किल? न पूर्णं न न शब्दस्य एव वा? आमां, बहु उत्तमः प्रश्नः। सः अन्यः प्रश्नः। येन विधिः तदन्तस्य इति सूत्रं किं वदति? तद् अन्तस्य। तदन्तः इत्युक्ते किं? यस्य कस्यचित् अन्ते अस्ति सः। परन्तु स इति पदमेव भवितुमर्हति। एकनिमिषं। तदन्तः इत्युक्ते किम्? सः यस्य अन्ते सः इति चिन्तयतु। एतस्य अर्थः यस्य अन्ते सः इत्युक्ते किम्? किञ्चित् विशेषणमस्ति। सः इति अत्र विशेषणम् अस्ति। सकारः। सकारः यस्य अन्ते सः। सः कः इति इत्यस्य अर्थः। तदन्तः इत्युक्ते किं? यस्य अन्ते भवति सः तदन्तः। साधारणतया वदामः चेत् किं वा उदाहरणं भवेत् अत्र? यस्य उदाहरणार्थं उदाहरणं किमपि मम मनसि न आगच्छति। तर्हि एतस्य विषये एव पुनरेकवारं वदामि। तदन्तः इत्युक्ते किं? किञ्चित् अस्ति, तत् कस्यचित् अन्ते भवति। यस्य अन्ते भवति तस्य विषये अस्ति तदन्तः। स्पष्टं वा? भ्रमः जातः? तत् स्पष्टं महोदय, किन्तु सम्पूर्णं शब्दमेव रेफः भवति वा? न न न, सः भिन्नः प्रश्नः। सोपानेन गच्छामः चेत् तदन्तः इत्युक्ते किं? यस्य अन्ते अस्ति सः। सकारः यस्य अन्ते अस्ति सः। तेन किं? यः शब्दः, कश्चन शब्दः, पुनरेकवारं लिखामि चेत् कश्चन शब्दः यस्य अन्ते सकारः। एतादृशाः सर्वे शब्दाः अत्र अन्तर्भूताः। यस्य कस्यचित् अन्ते सकारः भवति ते सर्वे शब्दाः। तदन्तस्य अपि स्थाने रेफः आदेशः इति येन विधिः तदन्तस्य इत्यस्य परिभाषासूत्रस्य अर्थः। एतावत्पर्यन्तं स्पष्टमस्ति वा? पदमेव एक अक्षरमेव अस्ति किल, इस् एव तत्र पदम् ईक्वल् टु पदन्त तस्य अन्तस्य सकारः अपि अस्ति, पदं सम्पूर्णमपि सकारः अपि अस्ति। तादृशम् अस्ति चेत् सत्यम्। अत्र प्रथमः किमस्ति? सकारस्य स्थाने रेफः आदेशः। एतस्य कः अर्थः? पदं किमस्ति अत्र? स एव। स इत्येव पदम्।
सकारस्य स्थाने रेफः आदेशः इत्यनेन किं सूचितमस्ति यदि सकार एव अस्ति किंचित् पदं तस्य स्थाने साक्षात् अर्थः सूत्रस्य तत्तु अत्र गृहीतमस्ति येन विधिः तदन्तस्य इति आगत्य अधिकं किमपि वदति इति चिन्तयतु। सूत्रस्य साक्षात् अर्थः वाच्यार्थः किं यदि केवलं सकार इत्येव पदम् अस्ति चेत् तस्य स्थाने रेफः आदेशः सूत्रस्य वाच्यार्थः। परिभाषा सूत्रम् आगत्य सूत्रस्य अर्थस्य बाधा न करोति तत्र अधिकं किमपि स्थापयति। स्पष्टम्? अत्र किम् एतेन सूत्रेण किं कृतं सूत्रस्य साक्षात् अर्थः यः अस्ति तत् यथा पूर्वम् अस्तु तस्य परिवर्तनं मा करोतु तत्र अधिकं किमपि स्थापयतु। अधिकं किं स्थापितम् एतेन परिभाषा सूत्रेण अत्र प्रथमं यत् उक्तमस्ति तत् सूत्रस्य साक्षात् अर्थः येन विधिः तदन्तस्य इति आगत्य अधिकं किं स्थापयति न तु केवलं सकारस्य पदस्य स्थाने रेफः आदेशः किन्तु यस्य शब्दस्य अन्ते सकारः तस्य शब्दस्य स्थाने अपि रेफः आदेशः। एतत् अधिकं कार्यं परिभाषा सूत्रेण अत्र वर्धितम् अस्ति। एतत् स्पष्टम्? महोदय एक प्रश्न अस्ति। हाँ। एके शब्दाः तत्र सन्ति तेषाम् अन्ते सकारः अस्ति चेत् तेषां परिवर्तनं भवति रेफः तत्र परिवर्तनं रेफ योजनेन भवति इति उक्तमस्ति। इति उक्तमस्ति परन्तु तत्र विशेषभावस्य सीमा नास्ति। विशेषण विशेष्य भावस्य विषयः कुत्र आगतः सूत्रस्य अवगमन समये। अत्र सूत्रे यदि वयं पदानि द्रक्ष्यामः तत्र सकारस्य इति पदस्य इत्यस्य विशेषणम्। आम् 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 सत्यं सत्यं। गृहं कस्य अस्ति सुन्दरस्य बालकस्य गृहम्। आम् बालकस्य गृहं तर्हि अत्र विशेषणम् अहं स्थापितवान् सुन्दरस्य बालकस्य गृहम्। तर्हि विशेषणं किम् अत्र सुन्दरस्य। अत्र सूत्रे किं भवति सकारस्य स्थाने रेफः आदेशः सकारस्य इति विशेषणं पदस्य। अवगतम्? तर्हि एतत् किं वदति सकारस्य इति विशेषणेन यत् कार्यम् उक्तम् अस्ति तत् कार्यं न केवलं विशेषणस्य किन्तु यस्य कस्यचित् पदस्य अन्ते तद् विशेषणं भवति तस्य पदस्य स्थाने अपि तत् कार्यम्। तर्हि पुनरेकवारम् अत्र पठन्ति चेत् विशेषणेन निर्दिष्टः विधिः सकारस्य स्थाने रेफः तं विशेषणं स्वीकृत्य अपि भवति इत्युक्ते किं सकारस्य स्थाने रेफः आदेशः तदन्तं स्वीकृत्य अपि च भवति इत्युक्ते यस्य पदस्य अन्ते सकारः अस्ति तस्य पदस्य स्थाने अपि रेफः इति भवति इति अत्र एतद् वाक्यं यदस्ति तद् वाक्यं परिभाषा सूत्रेण अत्र स्थापितमस्ति। स्पष्टं वा? अस्तु महोदय। सर्वेषां कृते स्पष्टता? स्मिता महोदयायाः प्रश्नः अस्ति तस्य चर्चा भवेदेव किन्तु एतावत् पर्यन्तं स्पष्टमस्ति चेत् तस्याः प्रश्नस्य चर्चां कुर्मः। तर्हि अत्र प्रश्नः उदेति। कः प्रश्नः? यस्य शब्दस्य अन्ते सकारः तस्य शब्दस्य स्थाने अपि रेफः आदेशः इति अर्थः अस्ति चेत् अस्माकम् उदाहरणं किमस्ति? रामस्तिष्ठति इति पश्यतु। ससुजुषोः रुः तस्य कः अर्थः? राम। अत्र सकार इत्येव पदमस्ति वा? वदतु कोऽपि। इत्यत्र अस्मिन् प्रसङ्गे पदं किम् अस्ति? केवलं सकारः अस्ति वा? रामस् इति पदमस्ति। केवलं सकारः एव अस्ति चेत् तस्य स्थाने रेफः आदेशः इति भवितुमर्हति किन्तु अत्र किमस्ति? रामस् इति पदम्। रामस् इति कीदृशं पदं? यस्य पदस्य अन्ते सकारः ईदृशं पदं रामस्। एतेन परिभाषा सूत्रेण किम् उक्तमस्ति? यस्य शब्दस्य अन्ते सकारः तस्य स्थाने अपि रेफः आदेशः।
तर्हि परिभाषासूत्रम् अनुसृत्य अत्र कार्यं कुर्मः चेत् किं भवति अत्र भवति र तिष्ठति इति कार्यं भवति। किमर्थं? रामस्य इत्यस्य स्थाने रेफः, येन विधिः तदन्तस्य रामस्पदस्य स्थाने रेफः आदेशः। स्पष्टं? तत्रापि क्लेशः, तद् भवितुं नार्हति, वयं जानीमः। तस्मात् कारणात् किं भवति, अन्यत् परिभाषासूत्रम् आगच्छति अलोन्तस्य। तत्र महोदय रामस्-लक्ष्मणस्-तिष्ठन्ति इति वर्तते चेत् रामस्-लक्ष्मणस्-तिष्ठन्ति इति अस्ति चेत् किं? रामः लक्ष्मणः तिष्ठन्ति। अवगतवान्। तर्हि रामस् लक्ष्मणस् तिष्ठति इति स्पष्टं? रामस्-लक्ष्मणस्-तिष्ठतः। तावदेव रामस्-लक्ष्मणस्-तिष्ठतः इति उदाहरणं। तर्हि अत्र कः वा प्रश्नः? तत्र सर्वत्र रामस् यत्र यत्र सकारः अस्ति अन्ते तस्य परिवर्तनं भवति। तस्य परिवर्तनं भवति, सत्यं। न केवलं रामस् पूर्णपदस्य स्थाने रेफः इति वदति एतत्। एतस्य परिभाषासूत्रस्य एव कार्यं कुर्मः चेत् अत्र किं भवति? र तिष्ठतः। यथा स्मिता महोदयेन पृष्टमस्ति, तस्य एष एव प्रश्नः। यदि पदस्य स्थाने रेफः भवति चेत् रामस्य इत्यस्य स्थाने रेफः, लक्ष्मणस्य इत्यस्य स्थाने रेफः। किमर्थं? लक्ष्मणस् इति कीदृशं पदं? शब्दस्य अन्ते सकारः, तस्य स्थाने रेफः। रामस् कीदृशं पदं? शब्दस्य अन्ते सकारः, तस्य स्थाने रेफः। तर्हि तत्र भ्रमः। तत्र अन्यत् परिभाषासूत्रम् अलोन्तस्य, तत् किं वदति? एकवारम् एतस्य सम्यक्तया अवगमनं भवतु। एतत् बहुवारम् आगच्छति सर्वत्र। तस्मात् कारणात् यद्यपि अस्माकं विषयः भिन्नः अस्ति अद्य, अस्य एकवारं अलोन्त्यस्य, क्षम्यतां, न तु अलोन्तस्य, अलोन्त्यस्य इति अस्ति प्रायः। अलोन्तस्य अत्रैव अस्ति। अलोन्त्यस्य, न तु अलोन्तस्य, क्षम्यतां, मया अत्र एतादृशमस्ति। तर्हि तस्य कः वा अर्थः? एतस्य अर्थः अस्ति षष्ठीविभक्त्या निर्दिष्टस्य शब्दस्य उक्तः आदेशः तस्य अन्तिमवर्णस्य स्थाने भवति। षष्ठीविभक्त्या निर्दिष्टस्य शब्दस्य उक्तः आदेशः न तु पूर्णं तस्य शब्दस्य स्थाने, किन्तु तस्य अन्तिमवर्णस्य स्थाने भवति। स्पष्टम्? उदाहरणार्थम् अस्माकं यद् उदाहरणम् अस्ति तदेव द्रक्ष्यामः। रामस्, अत्र शब्दस्य स्थाने सकारः। अत्र कस्य कार्यम्? अत्र षष्ठीविभक्तेः कार्यं खलु। पदस्य सकारस्य स्थाने रेफः, एतत् कार्यं षष्ठीविभक्त्या उक्तमस्ति। षष्ठीविभक्त्या उक्तमस्ति वा पञ्चमी विभक्त्या उक्तमस्ति? अत्र परकार्यं भवति, पूर्वकार्यं भवति, बहुदृशानि कार्याणि भवन्ति। अत्र यत् कार्यं भवति तत् कार्यं स्थाने एव षष्ठी स्थाने इति गृहीत्वा एव एतत् कार्यम्। एतादृशं कार्यं यत्र कुत्रापि भवति, षष्ठी विभक्त्या कस्यचित् पदस्य स्थाने किञ्चित् कार्यम् उक्तमस्ति चेत् तत्र न तु पूर्णशब्दस्य न तु पूर्णपदस्य, किन्तु तस्य अन्ते यः अन्ते इत्युक्ते किम्? अन्त्यस्य अलस्य, अन्त्यस्य। अत्र अलः अन्त्यस्य इति अर्थः। तत्र विभजनं कुर्मः चेत् अलः अन्त्यस्य
इति षष्ठी विभक्त्यन्तं पदानि। तस्य प्रथमा विभक्तं पदानि कानि? अल् अन्त्यः, सुन्दरः बालकः, सुन्दरस्य बालकस्य, सुन्दरस्य बालकस्य, सुन्दरः बालकः, एतावत्। अल् अलः, अन्त्यः अन्त्यस्य। स्पष्टम्? आम् एतत्तु तत्र प्रायः क्लेशः न भवेत्। अल् अन्त्यः अल्, यः अन्त्यः अल् अस्ति तस्य स्थाने। अन्त्यः इत्युक्ते अन्ते यः सः अन्त्यः। अन्तः इत्युक्ते किम्? एण्ड्। अन्त्यः इत्युक्ते अन्ते यः सः अन्त्यः। तदपि स्पष्टम्? अत्र किं भवति? अल् किमस्ति अत्र? अन्त्यः अल् किम् इत्यस्मिन् पदे? सकारः। सकारः सकारः। किमर्थम्? अन्त्यः अत्र किञ्चित् अस्ति, यत्किमपि अन्त्ये अस्ति, अन्ते अस्ति, तत् किमस्ति? अल् अस्ति वा नास्ति? अस्ति। अस्ति किमर्थम्? अल् प्रत्याहारे सर्वे वर्णाः सर्वे सन्ति। वर्णाः सन्ति। स्पष्टम्? तर्हि अन्ते यत्किमपि अस्ति तस्य स्थाने इत्येव उक्तमस्ति अलोन्त्यस्य इत्यनेन। न तु पदस्य, किन्तु पदस्य अन्ते यः अल् वर्णः तस्य स्थाने। तर्हि एतेन किं सूचितं? न तु रामस् इत्यस्य स्थाने, किन्तु सकारस्य स्थाने रेफः आदेशः। तर्हि अत्र कोऽपि वदेत् एतत् सर्वं किमर्थं? सूत्रे एव साक्षात् उक्तमस्ति खलु सकारस्य स्थाने रेफः आदेशः इति प्रश्नः वक्तुं शक्नोति वा कोऽपि? पृच्छेत् कोऽपि। सकारस्य स्थाने रेफः आदेशः इति साक्षात् सूत्रे एव उक्तमस्ति। तत्र येन विधिः तदन्तस्य तदनन्तरम् अलोन्त्यस्य, एतयोः परिभाषासूत्रयोः का वा आवश्यकता इति प्रश्नः वक्तुं शक्नोति कोऽपि। भवति वा भवत्सु भवतां मनसि तादृशः प्रश्नः? आं महोदय। तर्हि चिन्तयतु, सूत्रं वदति वा सकारस्य अन्त्यस्य सकारस्य स्थाने रेफा आदेशः इति? तत्र सूत्रं नास्ति, अतः एव क्लेशः भवति। कुत्र सत्यम्, आरम्भे अस्ति वा, मध्ये अस्ति वा, अन्ते अस्ति वा। बहु उत्तमम्। एषः सकारः पदस्य मध्ये भवेत्, आरम्भे भवेत्, अन्ते भवेत्, न तदा नास्ति चेत् साक्षात् सकारः एव आवश्यकम्। अत्र बहवः पर्यायाः सन्ति, यथा भवती उक्तवती। पर्यायः कानि के पर्यायाः अत्र भवितुम् अर्हन्ति? सकारः इत्येव पदं भवेत्, प्रथमः पर्यायः। नो चेत् सकारः पदस्य अन्ते भवेत्, नो चेत् आरम्भे। नो चेत् मध्ये। एतादृशानि विकल्पानि भवितुम् अर्हन्ति। एतेन सूत्रेण तत् किमपि स्पष्टतया उक्तं नास्ति। सः एव सन्देहः। यत्र कुत्रापि सन्देहः भवति तत्र परिभाषासूत्रस्य कार्यम्। स्पष्टं वा शैलजा महोदय? आम् तर्हि अनयोः सूत्रयोः कार्यं भूत्वा अन्ततो गत्वा साधारणतया एतस्य सूत्रस्य अवगमनं वयं स्वीकुर्मः, सः एव अर्थः। किन्तु व्याकरणदृष्ट्या आरम्भे एव तथा वक्तुं न शक्नुमः। किमर्थं? सूत्रे साक्षात् तथा उक्तं नास्ति। सकारस्य पदस्य स्थाने रेफा आदेशः इति सूत्रे उक्तमस्ति। तेन पदस्य अन्त्यस्य सकारस्य इति स्पष्टता नास्ति। तत् स्पष्टीकरणार्थं येन विधिः तदन्तस्य अलोन्त्यस्य अनयोः सूत्रयोः प्रसक्तिः। स्पष्टं वा इदानीं? बहु चर्चा जाता अत्र, किन्तु तेन तया यदि स्पष्टता भवति चेदेव। एकः प्रश्नः, अल् किमर्थं? सकारः एव अस्ति किल? उत्तमम्। अल् किमर्थम् इति प्रश्नः। सकार एव अस्ति किल? बहु उत्तमः प्रश्नः। अलोन्त्यस्य इति सूत्रं न केवलं विसर्गसन्धिविषये यत्र सकारः अस्ति तस्य स्थाने किं कार्यं भवेत् इत्यस्य विषये, यत्र कुत्रापि यदि षष्ठी विभक्त्या किमपि कार्यम् उक्तमस्ति तत्र इत्यस्य प्रसक्तिः। अस्माकम् उदाहरणे अत्र अस्माकं सूत्रस्य अवगमनसमये सकारस्य स्थाने
इति वयं द्रक्ष्यामः इदानीम्, इति वयं पश्यन्तः स्मः। किन्तु न केवलं तथा, यदि अन्यत् किमपि वर्णः अस्ति इति चिन्तयतु, अनुस्वारसन्धिविषये अपि वयम् एतत् सूत्रं पठितवन्तः बहु उत्तमं, बहु उत्तमं, तत्र बहु उत्तमं। मोनुस्वारः, बहु उत्तमम्, उत्तमम् उदाहरणं। मोनुस्वारः किं वदति एतत् सूत्रं? मह स्थाने अनुस्वारः। स्पष्टम्? एतस्य कः अर्थः? एकः अर्थः भवितुम् अर्हति म पदस्य स्थाने। अन्य अर्थः के? म पदस्य मध्ये, आरम्भे वा अन्ते भवेत्, यथा अहं पूर्वं लिखितवान्। म पदः सकारः यथा पूर्वं दृष्टवन्तः तथा अत्रापि चिन्तयतु। मकारः, एतादृश अर्थाः भवितुम् अर्हन्ति वा न? सूत्रे तु केवलं मह स्थाने अनुस्वारः इत्येव उक्तमस्ति। तर्हि म पदं भवति, तस्य पदस्य स्थाने एव अनुस्वारः वा कस्यचित् पदे, कस्मिंश्चित् पदे मकारः भवतु, अन्ते आरम्भे वा मध्ये, तस्यापि अनुस्वारः इति क्लेशः। तर्हि एतं सूत्रं किं वदति? मकारः पदस्य अन्ते। एतत् सूत्रम् इत्युक्ते परिभाषासूत्रे द्वे ये स्तः ते सूत्रे। तर्हि इत्यस्मिन् प्रसङ्गे अलोन्तस्य इत्यस्य किं कार्यं जातम् एतेन? पदस्य अन्ते अन्त्यस्य मकारस्य, अन्त्यस्य दृश्यते वा? अन्त्यस्य, अत्र किं भवति? मकारस्य स्थाने अनुस्वारः, क्षम्यताम्, इत्यस्मिन् प्रसङ्गे पदस्य अन्त्यस्य, अत्र मकारस्य। अस्माकम् उदाहरणे किम् अभवत्? यत् सूत्रम् अस्माभिः इदानीमेव दृष्टमस्ति तत्र किं भवति? पदस्य अन्त्यस्य सकारस्य स्थाने किं? रेफः। स्पष्टम्? अत्र अलोन्त्यस्य इति सूत्रम् आगत्य मकारस्य स्थाने किं भवति इत्यस्य विषये अपि स्पष्टीकरणं भवति एतेन सूत्रेण। महोदय, तर्हि अलादेः इत्यपि सूत्रम् अस्ति वा? अस्ति अस्ति, तस्य इदानीं चिन्ता मास्तु। अलादेः इति नास्ति, किन्तु तत्र पञ्चमी विषये अपि सूत्रमस्ति। सूत्रं नो चेत् तत्र अन्यत् अस्ति, पुनः यथा आगच्छति तदा द्रक्ष्यामः। तस्य इदानीमेव चर्चा मास्तु। अत्र एव भ्रमजनकाः बहवः विषयाः सन्ति। शैलजा महोदय, स्पष्टं वा? अल् इति किमर्थम् अस्ति इति? महोदय, इति जनरल् पर्पस् अस्ति इति परिभाषासूत्रं, न केवलं विसर्गसन्धिविषये। यत्र कुत्रापि षष्ठी विभक्त्या कार्यं भवति तस्मिन् प्रसङ्गे अनयोः द्वयोः सूत्रयोः कार्यं। के ते सूत्रे? येन विधिः तदन्तस्य अलोन्त्यस्य। अस्तु, धन्यवादः महोदय। अत्र विसर्गसन्धि मध्ये वयं सु इति प्रथमं दृष्टवन्तः किल? अत्र विसर्गसन्धि मूलरूपं दृष्ट्वा तत् करणीयं वा? तत् सन्धिविषये वयं पठितवन्तः, तस्मिन् समये मूलरूपं न दृष्टवन्तः। सत्यं, केवलं विसर्गसन्धिविषये एव तादृशी भिन्ना प्रक्रिया। अस्तु। तत्र बह्व्यः चर्चाः सन्ति। विसर्गसन्धिविषये एतादृशं कार्यं न तु अन्यत्र भवितुमपि नार्हति, अत्र एव भवति। आम्, अत्र रामः तिष्ठति। रामः इति किम् अस्ति? आरम्भे राम इत्यत्र रामप्रातिपदिकं सु इति सुप्रत्ययः, तत्र उपदेशे जनुनासिक इत्यनेन उ इत्यस्य इत्संज्ञां भूत्वा लोपः, अवशिष्टः केवलं सकारः। स्पष्टम्? युबि महोदय,
यः प्रश्नः भवान् पृष्टवान् तस्य समाधानं आं जातं वा न? महोदय, अति अस्तु। उत्तमं, वेरी क्लियर्। अस्तु अस्तु, स्पष्टता जाता चेत् समयस्य अपि। अस्तु, तर्हि अस्माभिः कानि सूत्राणि पठितानि? ससजुषोः रुः इति प्रथमं सूत्रम् अत्र उदाहरणे एव द्रक्ष्यामः। एतत् सर्वं मार्जयामि, आवश्यकता नास्ति। एतादृशं कार्यम् अस्माभिः दृष्टमस्ति। तर्हि सन्धिपुस्तके वयं गतकक्षायां दृष्टवन्तः, कानिचन उदाहरणानि दृष्टवन्तः। स्मरन्ति वा कियत्पर्यन्तं वयं दृष्टवन्तः? 3-15 पुटे आरभ्य विसर्गः प्रथमम् उदाहरणं दृष्टवन्तः। कर्कषव्यञ्जनानि सकार विसर्गः शश, आम्, उत्तमम् उत्तमम्। तर्हि सूत्राणाम् एकवारं पुनरावलोकनं कुर्मः चेत् ससजुषोः रुः इत्यस्य तु अर्थः स्पष्टः। खरवसानयोर्विसर्जनीयः किं वदति? रः पदस्य विसर्जनीयः खरवसानयोः। तर्हि सप्तम्यन्तम् अत्र पदमस्ति खर्, तथैव अवसाने इति। खरि अवसाने यदि अनन्तरं रः पदस्य विसर्जनीयः भवति, कदा भवति? यदि तत्र परपदस्य आरम्भे खर् वर्णः नो चेत् अवसानम् अस्ति चेत्। स्पष्टम्? इत्यस्य उदाहरणानि अपि दृष्टानि अस्माभिः अत्रैव। अत्र किं भवति? एषः रेफः, रः पदः, रः। अत्रापि अलुन्त्यस्य इत्यस्य सर्वं कार्यं जातं। तर्हि अन्ततो गत्वा किं? रकारस्य स्थाने विसर्गः खरि अवसाने च इति अस्माकं तात्पर्यार्थम्। तर्हि अत्र रकारस्य स्थाने ससजुषोः रुः इत्यनेन किमर्थं कर्यवसाने इति न अभवत्? कः प्रश्नः? अत्र खर् खरि अवसाने अवसाने करवसानयोः इति भवति, परन्तु किमर्थं खर्यवसाने इति न? तथा न भवति। समासविषयः सः, समासविषयः सः। अस्तु अस्तु। यथा उदाहरणार्थं रामः अस्ति, लक्ष्मणः अस्ति, मम भक्तिः अस्ति। कुत्र अस्ति? रामे अस्ति, लक्ष्मणे च अस्ति। कथं वा वदामि? रामलक्ष्मणयोः। स्पष्टं? रामलक्ष्मणौ तयोः मध्ये, तर्हि रामलक्ष्मणयोः। तत्र न रामे लक्ष्मणयोः इति, रामलक्ष्मणयोः इत्येव, तावदेव अत्रापि समासविषयः। अस्तु, तर्हि ससजुषोः रुः सकारस्य स्थाने रेफः। अत्र रकारस्य स्थाने यतः अत्र तकारः अस्ति, तस्मात् कारणात् तकारः खर् वर्णः, प्रथमसदस्यः खलु, तवर्गस्य खर् वर्गे अस्ति, तस्मात् कारणात् रकारस्य स्थाने विसर्जनीयः एतेन सूत्रेण। एतस्य सूत्रस्य कार्यम् अत्र पश्यन्तु, एतस्य सूत्रस्य कार्यम् अत्र अस्ति, तत्तु स्पष्टं भवति प्रायः। तर्हि एतेन सूत्रेण किं जातं? रकारस्य स्थाने विसर्गः, अनन्तरं विसर्जनीयस्य सः इति सूत्रं। तस्य किं? विसर्जनीयस्य सः कदा? खरि। यदि अनन्तरं खर् वर्णः अस्ति चेत्, अत्र किम् अस्ति? खर् वर्णः तु अस्ति एव, तर्हि विसर्जनीयस्य सकारः भूत्वा अनन्तरं वर्णमेलनम्। एतद्वयं पठितवन्तः, दृष्टवन्तः, उदाहरणानि च दृष्टवन्तः। अनन्तरं किमस्ति? अत्र वा शरि इति एकं सूत्रमस्ति। तत् किं वदति? विसर्जनीयस्य सः विसर्जनीयः वा शरि संहितायाम्। अत्र किमस्ति? खरि अस्ति चेत् अत्र किं भवति? शरि। शर् प्रत्याहारे के वर्णाः अन्तर्भूताः? शकारः, शकारः, सकारः। कति वर्णाः? त्रयः वर्णाः। वर्णः इति पुल्लिङ्गपदं, त्रयः वर्णाः, वर्णत्रयम्। यदि एतेषु कश्चन अन्यतमः वर्णः
अनन्तरमस्ति चेत् विसर्जनीयस्य एतत् सूत्रं किं वदति? विसर्जनीयस्य सः खरि अस्ति चेत् शर् प्रत्याहारे ये वर्णाः ते खर् प्रत्याहारे अपि अन्तर्भूताः अस्ति वा नास्ति? अस्ति। अस्ति एव, सत्यं। खर् मध्ये शर् अपि अन्तर्भूतः। अत्र खर् मध्ये के वर्णाः? प्रथमद्वितीयसदस्याः, तदनन्तरं श श स इति आहत्य खर् प्रत्याहारे कति वर्णाः? 13 वर्णाः। पञ्च प्रथमसदस्याः, पञ्च द्वितीयसदस्याः, अनन्तरं श श स 13 वर्णाः। स्पष्टं? खर् प्रत्याहारे तेषु शर् प्रत्याहारे 3 वर्णाः एव। अत्र विशेषता अस्ति किञ्चित्। एतत् सामान्यनियमः। यदि खर् अस्ति अनन्तरं चेत् विसर्जनीयस्य सकारः भवति, किन्तु यदि शर् प्रत्याहारे ये वर्णाः सन्ति तेषु कोऽपि भवति चेत् विसर्जनीयः सकारः 2 अपि भवितुम् अर्हन्ति। इत्युक्ते किं? विसर्जनीयः यथा पूर्वं वा तिष्ठेत्, नो चेत् तस्य सकारः भवेत् इति विकल्पद्वयम्। स्पष्टं? विकल्पद्वयं कौ अत्र? के विकल्पे अत्र? एकः तु विसर्जनीयस्य यथा पूर्वं विसर्जनीय एव, अन्यः विकल्पः सकारः। तर्हि उदाहरणं द्रक्ष्यामः चेत् अत्र किम् उदाहरणम्? अत्र किमस्ति? अत्र पयोः शीतलं वा? आम्, पयः शीतलं। पयः शीतलम्। अत्र किं किं भवेत्? आरम्भे किं भवेत्? पयः इत्यस्य स्थाने प्रथमे किं सोपानं वदतु? कः वदेत्? गुरुराज महोदय वदतु। पयः स्थाने पयस् भवति। पयस् भवति। उत्तमं। तत्र ससजुषोः रुः योजनेन तत्र पयर् शीतलं भवति। तेनेन किं भवति अत्र? पयर् तत्र रकारः भवति। सकारस्य रकारः पयर् भवति। शीतलं भवति। उत्तमम्। अनन्तरं खरवसानयोर् विसर्जनीयः सूत्रेण तत्र रकारस्य स्थाने विसर्गः भवति। विसर्जनीय। किमर्थम् अत्र खरवसानयोः विसर्जनीयः कदा भवति? तत्र खर् अस्ति, खरि। आम्, तथा एव। खर् अस्ति तत्र। उत्तमं। शीतलं। तर्हि अनन्तरं शीतलं भवति। तदनन्तरं विसर्जनीयस्य सः तत्र विसर्जनीयः तत्र विसर्गस्य स्थाने सकारः भवति इति भवेत्। तर्हि अत्र किं भवति? अत्र शकारः न तु केवलं खर् प्रत्याहारे, सः शकारः शर् प्रत्याहारे अपि अस्ति। तस्मात् कारणात् इत्यस्य सूत्रस्य प्रसक्तिः न भवति, अपवादरूपेण वाशरी आगच्छति। यदि वाशरी न आगच्छति अत्र चेत् तस्य किमपि प्रयोजनमेव नास्ति। कः अर्थः इत्यस्य? वाशरी इति कार्यं कदा करोति? शर् प्रत्याहारस्य वर्णः अनन्तरमस्ति चेत्। स्पष्टं? खर् प्रत्याहारे 13 वर्णाः, तेषु 3 वर्णाः एव शर् प्रत्याहारे। यत्र कुत्रचित् शर् प्रत्याहारः अस्ति अनन्तरं शर् प्रत्याहारस्य वर्णः, तत्र एतस्य सूत्रस्य प्रसक्तिः भवति चेत् एतस्य किमपि कार्यमेव प्रयोजनमेव नास्ति। तस्मात् अपवादसूत्रं यत्र अस्ति सः एव मूलसूत्रस्य बाधां कृत्वा आगत्य स्वस्य कार्यं करोति। वाशरी इति अपवादसूत्रं कस्य? विसर्जनीयस्य सः इत्यस्य। अपवादसूत्रं यत्र अस्ति तत्र किं भवति? यत्र अपवादसूत्रस्य प्रसक्तिः तत्र तस्य एव प्रसक्तिः, तत्र मूलसूत्रस्य प्रसक्तिः भवितुं नार्हति इति सामान्यनियमः। तर्हि अत्र वाशरी इति आगत्य किं वदति? अत्र विकल्पद्वयं। के ते विकल्पाः? तत्र किमर्थं विसर्जनीय एते विकल्पे अत्र पयः शीतलं, पयः शीतलं। पयः तदेव तिष्ठति, पयः शीतलं। अन्यत् पयः शीतलं, पयः शीतलं तत्र शकारः भवति। शकार शीतलम् इति भवति। अन्यत्
एतत् स्पष्टं। तर्हि वाशरि इत्यस्य विकल्पद्वयमत्र। विकल्पः इति पुल्लिङ्ग वा नपुंसकलिङ्ग वा? मम भ्रमः जातः। स्मरति वा कोऽपि? पुल्लिङ्ग इत्येव। पुल्लिङ्ग इत्येव वा? विकल्पम् इति अस्ति वा विकल्पः इति अस्ति? प्रायः विकल्पः लिङ्गेषु भवति। मेस्कुलिन् इति दत्तमस्ति। Masculine. विकल्पः न तु विकल्पं, विकल्पः प्रायः। अस्तु। इति प्रमाण स्पोकन् संस्कृत .org इति प्रमाणरूपेण न द्रष्टुं शक्नुमः। अत्र बहवः अर्थाः सन्ति, किन्तु सामान्यतया तस्यापि उपयोगं भवितुम् अर्हति। अस्तु, तर्हि अत्र एतेन सूत्रेण किम्? अत्र विकल्पद्वयं, द्वौ विकल्पौ, एकः विकल्पः विसर्जनीयस्य सः नो चेत् विसर्जनीयः एव सः भवति, नो चेत् यथा पूर्वं तिष्ठति। तर्हि अत्र अग्रे किम्? यत्र विसर्जनीयस्य विसर्जनीयः एव तिष्ठति तत्र किं भवति? कथं वा लिखामः तत्र? एतादृशम् एकमेव पदम्। अत्र पदद्वयं नास्ति, विसर्गः पदस्य मध्ये आगच्छति अत्र। किमर्थम्? अत्र कार्यं जातं, कार्यं भूत्वा इति एकमेव पदं सन्धिं भूत्वा। स्पष्टम्? अत्र पदद्वयम्, एतस्मिन् सोपाने पदद्वयम् अस्ति, किन्तु अत्र एतस्मिन् विकल्पे पदमेकमेव। अनन्तरम् अत्र किं भवति? सकारस्य शकार भवति, पयश्शीतलं भवति। कथं वा तस्य तत्परिवर्तनं? तत्र जश्च सन्धि भवति। स्तोः स्तुनाश्चुः। उत्तमं। श्चुत्वसन्धिः। स्तोः श्चुना प्रभावेन श्चुः भवति। तर्हि सकारस्य किं? शकारः। तर्हि अत्र आरम्भे पयश् शीतलम् इति रूपं मिलित्वा अन्ते किं? पयश्शीतलम् इति रूपं। स्पष्टम्? महोदय, अवसानस्य लोपः इति कीदृशः सन्धिकार्यम्? इत्युक्ते किम्? पयः शीतलं, पयः शीतलं, तत्र अवसानस्य लोपः भवति किल? अवसानस्य लोपः इत्युक्ते अवसानं पयः स्पेस् शीतलं, पयः शीतलम् इति संहिता भवति, अवसानं नास्ति, लोपः भवति। अत्र वा? एतस्य वा? अत्र केवलं वर्णमेलनम् इति वक्तुं शक्नुमः। अत्र केवलं वर्णमेलनम्। अत्र किमपि कार्यं भवितुम् अर्हति वा? प्रथमपदस्य अन्ते शकारः, द्वितीयपदस्य आरम्भे शकारः इत्यस्मिन् अवसरे अन्यस्य कस्यचित् सूत्रस्य प्रसक्तिः अस्ति वा? नास्ति। तदा किं भवति? केवलं वर्णमेलनं, तावदेव। तादृशमेव पूर्वपदम् अपि, पयः शीतलं, पयः शीतलं, पयः शीतलं, पयः। अत्रापि सत्यं विकल्पम्। आम्, अत्र पदद्वयं मध्ये अत्र विरामः इति चिन्तयितुं शक्नुमः। विरामः इति न, स्पेस् वा किमपि चिन्तयतु, किन्तु अत्र केवलं वर्णमेलनम्। अत्र अन्यत् किमपि कार्यं न भवितुम् अर्हति। किमर्थम्? एतत् कार्यं जातं पूर्वमेव। पयः शीतलम् इत्यस्य स्थाने पयः शीतलम्। अत्र को वा भेदः इत्यत्र इति एकं पश्यतु, इति द्वितीयं पश्यतु। यद्यपि द्वयोः स्थानयोः पदयोः रूपे समाने एव स्तः, तर्हि अत्र कश्चन भेदः। प्रश्नः स्पष्टः वा? अत्र पयः शीतलम्, अत्रापि पयः शीतलम्। अनयोः कः भेदः? वदतु कोऽपि। पयः शीतलं प्रथम तत्र अस्ति, द्वे पदे दे आर् सेपरेट् वर्ड्स्। सत्यम्। अनन्तरं
सन्धिं भूत्वा एकमेव पदं भवति। तत् कार्यं तु अत्र जातम्, आम्। किन्तु अत्र कः भेदः? यथा पूर्वं दृश्यते तथा एव अत्रापि दृश्यते खलु। सन्धि पैप्लैन् औट्पुट् भवति, सत्यं पूर्वं तु इन्पुट् भवति। सत्यम्। अत्र इत्यस्मिन् रूपे वाशरि इत्यस्य कार्यं जातम्। स्पष्टम्? इत्यस्मिन् एतत् सोपानं यत्र अस्ति तत्र वाशरि इति सूत्रम् आगत्य पश्यति, मम अत्र कार्यं भवेत्। तस्य कार्यं कार्यस्य भूत्वा द्वे there are two सत्यं options have been shown. द्वौ विकल्पौ अत्र सत्यम्। इत्यनेन सूत्रेण कार्यं जातं, तस्य कार्यस्य द्वे फले, एकं फलम् अस्ति पयः शीतलं, द्वितीयं फलम् अस्ति पयः शीतलम्। इत्यस्मिन् प्रसङ्गे पुनः अनन्तरम् अष्टाध्याय्यां यानि सूत्राणि सन्ति, 400 सूत्राणि, तानि सर्वाणि आगत्य पश्यन्ति कस्य कार्यं भवेत् अत्र इति। स्पष्टं? सूत्राणां कार्यं कथं भवति? प्रत्येकस्मिन् सोपाने सर्वाणि सूत्राणि सम्पूर्ण अष्टाध्यायी आगत्य पश्यति प्रत्येके सोपाने इति अस्माकं चिन्तनं भवेत्। इत्यस्मिन् सोपाने किं भवति? पयः शीतलम् इति कार्यं जातं वाशरि इत्यस्य। तर्हि पुनरेकवारं वाशरि इति कार्यं करोति वा? अत्र न करोति, तस्य कार्यं तु जातं। तर्हि इत्यस्य वर्णमेलनं, साक्षात् वर्णमेलनम् इत्यस्य भूत्वा एतत् भवितुम् अर्हति वा इति चिन्तयतु। पयः शीतलम् इति अत्र अस्ति सोपानं, तस्य साक्षात् वर्णं मेलनं भूत्वा पयः शीतलम् इत्येव चिन्तयितुं शक्नुमः वा? न। किमर्थं न? किमर्थं? तत्र वाशरि आगत्य वदति मम कार्यमस्ति अत्र इति। इत्यस्मिन् सोपाने वाशरि इति सूत्रम् आगत्य वदति अत्र मम कार्यं भवेदेव, तस्य कार्यम् अत्र जातं। यदा तस्य कार्यं जातं तदा सर्वाणि सूत्राणि अष्टाध्याय्यां यानि सन्ति तानि आगत्य पश्यन्ति कस्य सूत्रं भवितुं, कस्य कार्यं भवितुम् अर्हति, न कस्यचित् कार्यं भवितुम् अर्हति इत्यस्मिन् प्रसङ्गे। तस्मात् केवलं वर्णमेलनं। यथा अत्र इत्यस्मिन् विकल्पे पश्यन्तु, अत्र पयः शीतलं जातं, तत्रापि सर्वाणि 400 सूत्राणि आगत्य पश्यन्ति। तत्र स्तोहोश्चुनाश्चुः वदति इदानीं काले मम कार्यं भवेदेव। तत् सूत्रं पूर्वमपि तत्र तिष्ठति एव, किन्तु तस्य कार्यं कुत्रापि नास्ति एतावत् पर्यन्तं। यदा एतद् रूपं जातं तस्मिन् प्रसङ्गे स्तोहोश्चुनाश्चुः सूत्रं वदति इदानीं मम कार्यं भवेत्। तेन किं भवति? सकारस्य शकारः। इत्यस्मिन् प्रसङ्गे किं? पुनः एकवारं सर्वाणि 400 सूत्राणि आगत्य पश्यन्ति कस्य कार्यमिति, कस्यचित् अपि कार्यं नास्ति, तस्मात् वर्णमेलनम् इति अस्माकं चिन्तनम्। इट्स् लैक् स्टेट् मशीन्। यदि साफ्ट्वेर् मध्ये किमपि चिन्तनं कर्तुम् इच्छन्ति जनाः चेत्, स्पष्टं वा? सूक्ष्मभेदः, यदि भ्रमः भवति चेत् चिन्ता मास्तु, किन्तु सूक्ष्मभेदः अस्ति अत्र। सरेम अग्रे? आम् महोदय। अग्रिमम् उदाहरणं श्रीधरः षष्ठः। जयकृष्ण महोदय वदतु एकवारं। श्रीधरः षष्ठः। प्रथमरूपं श्रीधस् वा षष्ठ? किं भवति अत्र? प्रथमरूपं श्रीधस् न, श्रीधरस्। श्रीधरस् श्रीधरस् षष्ठः। श्रीधरस् ससुजोषोः रुः तत्र सूत्रस्य कारणे सकारस्य ऋकारः भवति। श्रीधरः श्रीधर षष्ठः। श्रीधरर् अनन्तरं षकारः खर् प्रत्याहारे अस्ति, खरवसानयोः विसर्जनीयः सूत्रस्य कारणे
विसर्गः आदेशः श्रीधरः षष्ठः अनन्तरं विसर्जनीयस्य सः निमित्तं श्रीधरस् न तत्र विसर्जनीयस्य सः आगत्य पश्यति मम कार्यं भवेदेव किन्तु तस्मात् पार्श्वभागे अन्यत् सूत्रमस्ति वाशरी सः वदति तस्य कार्यं न भवति मम कार्यमेव भवेत् अहं विसर्जनीयस्य सः इत्यस्य सूत्रस्य अपवादसूत्रं मम कार्यं यत्र भवति तत्र मम एव प्रथमस्थानम् तन्निमित्तं श्रीधरः षष्ठः एकं इति रूपम् उत्तमं द्वितीयरूपं श्रीधरस् षष्ठः सत्यं तर्हि एतद् रूपं वाशरी इत्यस्य फलितम् तर्हि अत्र अनयोः वर्णमेलनम् एकस्मिन् पक्षे एतावत् अत्र किं भवति ष्टुनाष्टुः हा तेन कथम् एतस्य उच्चारणम् अत्र शकारः त्रिवारम् आगच्छति करोतु उच्चारणम् श्रीधरषष्ठः तावदेव उत्तमम् अनन्तरं भक्तस्सेवते शैलजा एकः प्रश्नः अस्ति अत्र श्रीधरः षष्ठः तत्र षष्ठः परं तत्र यः विसर्गः अस्ति तत्रैव तत्रापि ससजुषोः रुः अनन्तरं खरवसानयोः विसर्जनीयः भवति वा भवति भूत्वा अनन्तरं विसर्गः तिष्ठति किल सत्यं सत्यम् इत्यस्य अपि यदि चिन्तनं कुर्मः चेत् यदि एतावदेव पदमस्ति अनन्तरम् अवसानम् अस्ति चेत् किम् इति चिन्तयति चेत् तत्र सा एव प्रक्रिया अत्रापि विसर्गः नास्ति आरम्भे षष्ठस् इति अस्ति तस्य ससजुषोः रु इति रेफः अनन्तरं खरवसानयोः विसर्जनीयः खरवसानयोर्विसर्जनीयः इति सूत्रेण रकारस्य स्थाने विसर्गः अवसानमस्ति इत्यस्मात् कारणात् तदनन्तरं किमपि कार्यं भवितुं नार्हति कस्यापि सूत्रस्य प्रसक्तिः एव नास्ति तथा विसर्गरूपेण एव तिष्ठति धन्यवादः उत्तमप्रश्नः शैलजा पेमाराजु महोदय प्रयत्नं करोतु भक्तस्सेवते इति भक्तः सेवते अत्र ससजुषोः रुः सूत्रस्य प्रसक्तिः सूत्रस्य कारणेन विसर्गस्थाने सकारः आगच्छति भक्तर् सेवते भक्तर् सेवते आगच्छति भक्तर् सेवते भवति तदनन्तरं रकारस्य स्थाने पुनरपि विसर्गः खरवसानयोर् विसर्जनीयः सूत्रस्य कारणेन विसर्गः आगच्छति विसर्गस्थाने पुनरपि सकारः आगच्छति विसर्जनीयस्य सः भवति वा तस्य कार्यमत्र विसर्जनीयस्य सः इति एकं सूत्रं तस्य अपवादसूत्रं वाशरी यत्र शरि इत्यस्य कार्यं भवति वाशरी इत्यस्य तत्र इत्यस्य सूत्रस्य कार्यं भवितुं नार्हति वाशरी आगत्य अत्र वदति मम कार्यम् इति तस्य तत्र विसर्गः आगच्छति भक्तस् सेवते वर्णमेलनं भवति तत्र विकल्पद्वयं तत्र भक्तः सेवते यथामत्र दर्शयन् अस्मि वाशरी इत्यस्य सूत्रस्य यत्र प्रसक्तिः तत्र विकल्पद्वयम् एकस्मिन् पक्षे विसर्जनीयस्य सकारः
द्वितीये पक्षे विसर्जनीयस्य विसर्जनीयः एव इति कार्यविकल्पद्वयम्। तर्हि अत्र एतस्य किं भवति? एकस्मिन् पक्षे भक्तः सेवते भक्तः सेवते, अत्र विसर्जनीयस्य स्थाने विसर्जनीयः इति कार्यम्। अत्र कार्यं जातं, यद्यपि रूपं समानमेव दृश्यते, अत्र कार्यं जातं। द्वितीये पक्षे विसर्जनीयस्य स्थाने सकारः आम् इति अत्र दत्तमस्ति। विसर्जनीयस्य विकल्पद्वयं, प्रथमः विकल्पः सकारः आदेशः, द्वितीयः विकल्पः विसर्जनीयः। एषः विसर्जनीयः आदेशः, एषः विसर्जनीयः आदेशः कस्य स्थाने? इत्यस्य विसर्जनीयस्य स्थाने। तर्हि अत्र इत्यस्य विसर्जनीयस्य स्थाने एषः विसर्जनीय आदेशः, तर्हि अत्र कार्यं जातं, वाशरि इत्यस्य कार्यं जातम् एतत् विकल्प प्रथमे पक्षे। स्पष्टं? तर्हि तर्हि अनन्तरं आदेशस्य विसर्जनीयः किञ्चित् बलं जास्ति, अतः बृहत् विसर्जनीयः भवति। तथा किमपि नास्ति महोदय। तदनन्तरं किमपि कार्यं नास्ति इत्येव, बृहत् इति कापि संज्ञा नास्ति। इत्युक्ते विसर्गस्थाने विसर्गः आगच्छति। सत्यं, विसर्गस्य स्थाने विसर्ग एव इति प्रथमः पक्षः। द्वितीये पक्षे सकार। अत्र किमपि अन्यत् कार्यं भवितुमर्हति? न, वर्णमेलनमेव तावदेव इति अन्तिमं रूपम्। स्पष्टम्? एतत् स्पष्टमस्ति चेत् अग्रिमम् एकं सूत्रं द्रक्ष्यामः। 5 निमिषम् अवशिष्टम्। अग्रिमं सूत्रमस्ति कुप्वोः कप्वौ च इति सूत्रम्। कुप्वोः कपौ च, कुप्वोः कपौ च इति सूत्रम्। अत्र कुप्वोः इत्यस्य का विभक्तिः? सप्तमी विभक्तिः। अनुवृत्तिः, आम्, अनुवृत्तिः अस्ति अत्र। एकनिमिषम्। विसर्जनीयस्य इत्यस्य अनुवृत्तिः 8336 इति सूत्रं। 34 इत्यस्य प्रायः संख्या मया सम्यक्तया न लिखिताः। कुप्वोः इत्यस्य 38 दत्तमस्ति महोदय। 37 ओके। अत्र 37 करणीयम्। अत्र कुप्वोः 37। तर्हि अत्र पश्यन्तु 34, 36, 37। 34 अस्ति विसर्जनीयस्य सः इत्यस्मात् एव विसर्जनीयस्य इत्यस्य अनुवृत्तिः अत्र 36 मध्ये 26तमे सूत्रे। तथैव 37तमे सूत्रे अपि विसर्जनीयस्य इत्यस्य अनुवृत्तिः। तर्हि आहत्य किं? विसर्जनीयस्य कपौ कुप्वोः च। तर्हि अत्र कपौ इति लिखितमस्ति, किन्तु अत्र जिह्वामूलीयः ककारः इति चिन्तयतु। अत्र मध्ये तस्मात् ककारस्य पूर्वं जिह्वामूलीयः अस्ति, अत्र पकारस्य पूर्वम् उपध्मानीयः इति स्मरन्ति वा सर्वे? जिह्वामूलीयः उपध्मानीयः इति अयोगवाहः। तर्हि अत्र उदाहरणं दृष्ट्वा प्रायः तस्यापि स्पष्टीकरणं भवेत्। तर्हि एतत् सूत्रं किं वदति? यदि अनन्तरं ककारः पकारः, अत्र कूपु इति अस्ति, न तु केवलं ककार पकार, किन्तु कवर्गस्य पवर्गस्य कश्चन वर्णः अनन्तरम् अस्ति चेत् तस्य उपध्मानीयसहितककारः, क्षम्यतां, जिह्वामूलीयसहितककारः नो चेत् उपध्मानीयसहितपकारः इति भवेत् इति सूत्रं वदति। उदाहरणं द्रक्ष्यामः तेन। परन्तु मृदुव्यञ्जनककारः अपि चेत् अस्ति चेत् तर्हि जिह्वामूल्यः न भवति। आमामां। कु इत्युक्ते पूर्णं वर्गीय कवर्गः किल? सत्यं सत्यम्। उदाहरणं द्रक्ष्यामः। अत्र उदाहरणं किमस्ति? बालः करोति इति उदाहरणम्।
अस्माकं का प्रक्रिया युबि महोदय वदतु एकवारम्। अत्र प्रथमं तु असु ससुजोषो न, तस्मात् पूर्वं किं? तस्मात् पूर्वम् आरम्भे बालस् करोति। इत्यस्य चिन्तनम्। इत्यत्र आरभ्य अन्यानि सोपानानि। विसर्गसन्धिविषये अस्ति इत्यस्मात् कारणात् आरम्भे तस्य मूलरूपं किम् इति बालस्। स्थापयित्वा प्रथमं सोपानं, तदनन्तरम् अन्यानि सोपानानि। तत्र प्रथमसोपानं भवति ससजुषु इत्यस्य कार्यम्। तेन किं भवति? बालर् करोति। बालर् करोति। उत्तमम्। अनन्तरं खरवसानयो विसर्जनीयः अस्ति वा तस्य प्रसक्तिः कथं? ककार अस्ति, परः ककार खर् मध्ये अस्ति। खर् मध्ये अस्ति, अतः तर्हि किं भवति अत्र? तर्हि पदस्य खरवसाने विसर्गादेश। उत्तमं। बालः करोति अत्र। उत्तमम्। अत्र इदानीं किं भवति? अत्र कस्य प्रसक्तिः? अत्र विसर्जनीयस्य सः इति एकं सूत्रमस्ति। तस्य कार्यं भवेत्, नो चेत् वाशरी तस्य कार्यं भवेत्, नो चेत् कुपोः कपौ च इति सूत्रत्रयम्। अत्र वाशरी इति विसर्जनीयस्य सः इत्यस्य अपवादसूत्रम्, तथैव कुपोः कपौ च इत्यपि विसर्जनीयस्य सः इत्यस्य अपवादसूत्रम्। विसर्जनीयस्य सः कदा भवति? अत्र पश्यन्तु, विसर्जनीयस्य सः खरि भवति। विसर्जनीयस्य सः खरि। शरी किं वदति? यदि खर् प्रत्याहारे अहमपि अस्मि, तर्हि यदि शर् प्रत्याहारस्य कश्चन वर्णः अस्ति चेत् मम कार्यं भवेत्, न तु विसर्जनीयस्य सः इत्यस्य इति अपवादसूत्रम्। तथैव खर् प्रत्याहारे एव के सन्ति? क वर्गस्य के वर्णाः सन्ति? ककार खकार। ककार खकार यदा अस्ति तर्हि, नो चेत् प वर्गस्य पकार फकारः। यदि तेषु कश्चन वर्णः अस्ति चेत् इत्यस्य प्रसक्तिः। यथा वाशरी इत्यस्य अपवादरूपेण कार्यम् अस्माभिः दृष्टमस्ति, तथैव तर्हि इत्यस्मिन् प्रसङ्गे किं भवति? विसर्जनीयस्य स इत्यस्य कार्यं न भवति, तस्य स्थाने कुप्वोः कपौ च इत्यस्य कार्यम्। स्पष्टम्? यथा वाशरी अस्माभिः उक्तमस्ति तावदेव। एतत् सूत्रं किं वदति? च इत्यनेन अत्रापि विकल्पः सूचितः अस्ति। च इत्यनेन विकल्पः सूचितः अस्ति। विकल्पः किं? यथा पूर्वं यद्रूपम् अस्ति तद्रूपं, नो चेत् तस्य स्थाने अन्यत् कार्यम्। पूर्वं रूपं किमस्ति? बालः करोति इत्येव। अन्यत् रूपं किं? विसर्गस्य स्थाने किं भवति अत्र? जिह्वामूल्य। अत्र जिह्वामूलीयः ककारः, ककारसहित जिह्वामूलीयः जिह्वामूल्य इत्युक्ते जिह्वामूल्यककार एव। क्षम्यताम्, अत्र प्रायः अहं भिन्नतया उक्तवान्, किन्तु अत्र केवलं जिह्वामूल्य लिखितुं न शक्नुमः खलु, तस्मात् कारणात् ककारः उक्तः अस्ति अत्र। अत्र एतद् भवति अत्र बालः करोति। आम्, इत्युक्ते किम् अत्र? एतत् जिह्वामूल्यः वा उपद्मानीयः? जिह्वामूल्यः एव। क अस्ति परे, अतः जिह्वामूल्यः एव। प अस्ति चेत् एव उपद्मानीयः भवति। उत्तमं। ककार खकार पूर्वं, ककार खकार ककाराभ्यां पूर्वम् एतादृशं चिह्नम् अस्ति चेत् तत् जिह्वामूल्यः सूचयति। ककार खकाराभ्यां पूर्वम् अर्धविसर्गसदृशः चिह्नः दृश्यते चेत् सः चिह्नः जिह्वामूलीयस्य। यदि अत्र पकार फकार अस्ति चेत्
सः एव चिह्न तदेव चिह्नं चिह्न इति तस्य लिङ्गं न स्मरामि तद् उपद्मानीयः सूचयति स्पष्टं वा महोदय भवान् कवर्ग पवर्ग उक्तवान् तर्हि अत्र उत्तमं तर्हि अत्र किम् अस्ति कवर्ग पवर्ग इति सर्वेषाम् अत्र गणना भवति किन्तु कवर्गे ये मृदुव्यञ्जनानि सन्ति ग घ ग्ण ते सन्ति चेत् तस्मिन् प्रसङ्गे अन्यत् कार्यमस्ति तद् द्रक्ष्यामः अग्रे अस्तु परन्तु सूत्रं कवर्ग पवर्ग इति वदति सत्यम् अस्तु अत्र गणना केवलं मृदुव्यञ्जनं कर्कशव्यञ्जनानि एव उत्तमप्रश्नः अत्र कुपोः इत्युक्ते किं कु पु अनयोः कूपु इत्युक्ते किं कु इत्युक्ते कवर्गः तत्र के भवति क ख ग घ क्न एते वर्णाः उच्चारणार्थे अत्र अकार स्थापितवान् अहमपि किन्तु एते वर्णाः अत्र भवन्ति तेषु केवलं ककार खकार विषये एव इत्यस्य सूत्रस्य कार्यं यदि ग ग ङ इति भवन्ति चेत् इति आगच्छन्ति चेत् तस्मिन् प्रसङ्गे अन्यस्य सूत्रस्य प्रसक्तिः अस्ति हसि च इति तदनन्तरं द्रक्ष्यामः प्रायः अत्र अहं लिखितवान् अत्र अस्ति तस्य कार्यम् अनन्तरं द्रक्ष्यामः एतस्य कार्यं स्पष्टं वा अत्र सुलभता कथं भवेत् इत्युक्ते विसर्जनीयस्य सः खरि इति मुख्यसूत्रं मूलसूत्रं तस्य वा शरि इति अपवादसूत्रं कदा भवति शर् अस्ति चेत् नो चेत् तत्रापि खर् मध्ये के सन्ति क ख ग घ ङ तथैव खर् मध्ये वदतु कोऽपि एकवारं क ख च वदतु कोऽपि अन्यः ठ तठ तथ ठ पफ ठ तथ पफ श शश स एते वर्णाः सन्ति तर्हि अनन्तरं खर् अस्ति चेत् किम् इति एतत् मूलसूत्रं तत्र यदि शश स अस्ति चेत् एतद् अपवादसूत्रम् अन्यत् कार्यं तत्र अनन्तरं क ख प फ इति अस्ति चेत् एतत् सूत्रम् अन्यत् कार्यं वदति स्पष्टं तर्हि विसर्जनीयस्य सः खरि इत्यस्य कार्यं कदा भवति एतान् वर्णान् विहाय च छ ट ठ त थ एतेषु कश्चन वर्णः अस्ति चेत् इत्यस्य साक्षात् कार्यं भवति यथा वयं पूर्वं दृष्टम् अस्माभिः रामः तिष्ठति तत्र तकारः अस्ति तत्र इत्यस्य कार्यं स्पष्टं प्रश्नः वा इत्यस्य विषये कोऽपि महोदय अष्टाध्यायी.com मध्ये विसर्जनीयस्य सः खरि इति सूत्रं पश्यामि चेत् अपवादसूत्रं किम् इति अपि आगच्छति वा इत्युक्ते किम् वा शरि अपि आगच्छति वा अहं विसर्जनीयस्य सः खरि तस्य सूत्रस्य अपवादानि सूत्राणि कानि इति कथं वा अत्र वा अत्र साक्षात् एव पश्यतु महोदय सर्वे अपि यदि भवन्तः इच्छन्ति दीर्घतया अध्ययनं भवेत् चेत् अत्र बहु उदाहरणानि सन्ति तथैव महाभाष्ये किम् इति सर्वमपि अस्ति तस्य विषये इदानीं चिन्ता मास्तु भवन्तः एव पश्यन्तु तत्र बहु दीर्घतया दत्तमस्ति सर्वं किन्तु एतस्य अवगमनार्थे कोऽपि प्रश्नः अस्ति वा अद्य ये विषयाः अस्माभिः दृष्टाः तेषां विषये विकल्पः कुत्र अस्ति तत्र बालः करोति
अनन्तरं हा। बालः करोति। हा, अत्र यथा पूर्वं बालः करोति तद्रूपमपि एकस्मिन् पक्षे समीचीनं। कुत्र अस्ति सूत्रं? सूत्रे च इति उक्तमस्ति। अस्तु। अत्र यथा पूर्वं वा नो चेत् अन्यत् किमस्ति, शाकल्यस्य इति कस्यचित् नाम अस्ति चेत्, नो चेत् अन्योत्तरस्याम् इति पदम् उपयुज्य महर्षि पाणिनिना विकल्पः सूचितः अस्ति, किन्तु अत्र केवलं चकार इत्यनेन एव विकल्पः सूचितः। यथा अत्र प्रायः दर्शयामि एकवारं। विसर्जनीयस्य सह कुप्पो कप्पो च। अत्र च इति अस्ति, विसर्गस्य ककारे ककारे परे जिह्वामूलीयः विसर्गः वा। विसर्गस्य ककारे खकारे परे विकल्पद्वयम्। प्रथमः विकल्पः विसर्गस्य यथा पूर्वं विसर्गः एव। द्वितीयविकल्पः विसर्गस्य स्थाने जिह्वामूलीयः। तथैव यदि अनन्तरं पकारः फकारः वा अस्ति चेत् प्रथमविकल्पः विसर्गस्य स्थाने विसर्गः एव। द्वितीयविकल्पः उपद्मानीयः। उपद्मानीयः कदा भवति? पकारे फकारे परे। जिह्वामूलीयः कदा? ककारे खकारे परे। यद्यपि द्वयोः चिह्नं तु साक्षात् समानमेव अस्ति। धन्यवादः महोदय। अत्र विकल्पः केन पदेन सूचितः इति भवत्याः प्रश्नः बहु समीचीनः। अत्र चकार इति अस्ति सूत्रे, तेन विकल्पः सूचितः। अत्र कुत्रचित् चर्चापि अस्ति वा, बोडस् महोदयेन दत्तम् अस्ति वा नास्ति इति न जानामि। तर्हि महोदय, भवान् यत् फलितरूपं लिखितवान् तत्र विसर्गः एकस्मिन् पदे एव लेखनीयं किल? अत्रापि बालः करोति विसर्गः। आमाम्, एतावत् इति वा? आम्, सत्यं। तथैव अत्रापि एकमेव पदम्। अस्तु। एतस्य उच्चारणं कथं भवति? अर्धखकारवत्। तस्मात् कारणात् एव पूर्वं बहुवर्षेभ्यः पूर्वं यदा वयं पठितवन्तः तदा अहम् एतादृशं लिखितवान्, बालः करोति इति। किमर्थं तादृशं न लेखितव्यं? तस्य मूलचिह्नम् एतादृशम् अस्ति, तस्य उच्चारणम् एतादृशं भवति इति उच्चारणविषये, किन्तु एषः साक्षात् अर्धखकार इति वर्णः नास्ति। इति वर्णः भिन्नः, तयोः समानता नास्ति। नाट् इक्वल् टु, कथं वा स्थापयामि, न इक्वल् टु न जानामि। ते भिन्नवर्णः, भिन्नौ वर्णौ। उत्तमः प्रश्नः, किन्तु तेषाम् उच्चारणं समानमेव। तर्हि अस्य प्रायः वेदेषु वा अन्यत्र कुत्रचित् भेदः भवेत्, न जानामि, किन्तु वर्णः तु भिन्नः। अस्तु, अन्यः प्रश्नः? नास्ति वा? तर्हि स्थगयामः अत्र। तर्हि भवन्तः गृहपाठं किं कुर्वन्ति स्म? किमपि गृहपाठं करणीयः खलु? किमपि गृहपाठं नास्ति महोदय, चेत् ग्रीष्मकालविरामाः सन्ति। भवान् विस्मृतवान् इति वयं सर्वे सन्तुष्टः। तथा वा? तर्हि किमपि कुर्मः येन अस्मिन् अध्यायस्य अभ्यासानेव सम्पूर्णं कुर्मः। विसर्गसन्धि तथा तु अध्यायः अस्ति, किन्तु मम एकनिमिषं, प्रायः अत्र महोदय, एक रिक्वेस्ट। Vidya Bhagini, you can are you able to distribute the Sandhi exhibits? महोदय, अहम् अद्य एव सुनीता भगिन्यै चर्चा कृतवती। सा प्रेषयति इति उक्तवती।
प्रायः यदि सा प्रेषयति अनन्तरम् अहं सर्वं सङ्ग्रहणम् अभवत्, परन्तु तस्याः एव अधुना स्थगितवती। वदतु युबि महोदय। Yeah, if you can distribute what you have, will be very useful. Just for review. अवश्येन महोदय, Thank अहं you. झटिति धन्यवाद. धन्यवाद. अस्तु। तर्हि किं कुर्मः, अत्र भगवद्गीतायां पञ्चदश अध्यायस्य वयम् 8 सूत्राणां प्रायः पठनं कृतवन्तः पूर्वं। 15 अध्यायस्य स्मरन्ति वा सर्वे? कियत् पर्यन्तं पठितवन्तः? मम स्मरणं तु अस्ति 8 श्लोकपर्यन्तमेव पठितवन्तः। तर्हि अन्येषु सूत्रेषु कुत्र के सन्धयः इत्यस्य विषये चर्चां गृहपाठरूपेण कुर्वन्तु कृपया। तत्रापि किं कुर्मः, प्रत्येकेन यदि सूत्रद्वयस्य एव सम्यक्तया कृतं चेत् उत्तमं। करोति वा गुरुराज महोदय? 9 and 10 आं महोदय। किम् अस्ति विसर्गसन्धिविषये वा? न तु केवलं भवन्तः तु सर्वे सन्धयः जानन्ति इदानीं। अस्तु, तर्हि अत्र 19 श्लोकः। आमां, भवान् करोतु। जयकृष्ण महोदय 11-12, आम्। शैलजा पेम्माराजु महोदय 13-14, यूबी महोदय 15-16, विद्या महोदय 17-18, शैलजा वेङ्कटरमण महोदय 19-20, तदनन्तरं स्मिता महोदय खलु भवती आरम्भिकस्य श्लोकस्य करोति वा? 1 and 2 15 आम्, एतस्यैव। आमां 1 and 2 अस्तु अस्तु, तर्हि अत्र स्थगयामः। अन्तिमां प्रार्थनां करोतु कृपया कोऽपि। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। Hari Om. So in next class, whatever verses you are doing, just be prepared to at least speak about it for whatever 2-3 minutes. अस्तु, तर्हि प्रेजेण्टेशन् इव वा दर्शयामि? दर्शयतु यथा उचितम्। अस्तु, धन्यवादः। धन्यवादः, पुनर्मिलामः। धन्यवादः। धन्यवादः महोदय। धन्यवादः महोदय।